अष्टमे पाठे रेफसन्धिं ज्ञास्यामः। अत्र रेफः नाम रवर्णः। अत्र रवर्णः भवति, विसर्गस्य स्थाने रवर्णः भवति। किन्तु कीदृशस्थितौ भवति, का स्थितिः सम्भवति तदा रेफः भवति, अत्र पश्यामः। यदि विसर्गात् पूर्वम् अ आ इत्येतौ वर्णौ विहाय यः कश्चित् स्वरः अस्ति तर्हि तदनन्तरं यदि मृदुव्यञ्जनम् अथवा कश्चित् स्वरः अस्ति तर्हि विसर्गस्य स्थाने रेफः भवति। इदानीम् अत्र पश्यामः, गुरुः इत्यत्र विसर्गः अस्ति। विसर्गात् पूर्वं यः स्वरः अस्ति सः अ अथवा आ इति नास्ति, उकारः अस्ति। विसर्गस्य अनन्तरं मृदुव्यञ्जनं बकारः इति अस्ति, तृतीयवर्णः अस्ति, अतः मृदुव्यञ्जनम् इति कारणेन विसर्गस्य स्थाने रेफः भवति। यदा एषः रेफः भवति तदा एतस्य लेखनं सामान्यतया वयं गुरुर्ब्रह्मा इति, अत्र एषः रेफः अत्र लिख्यते। एतस्य लेखनप्रकारः एवमस्ति, अतः गुरुर्ब्रह्मा अत्र एषः रेफः इति अस्ति। यदि व्यञ्जनवर्णः भवति अग्रे तर्हि उपरि गच्छति, किन्तु यदि स्वरः भवति तर्हि कथं भवति, अग्रिमे उदाहरणे पश्यामः। स्थाणुः इति अस्ति। अत्र विसर्गात् पूर्वं स्वरः अस्ति, किन्तु अकारः अथवा आकारः नास्ति। अतः विसर्गात् पूर्वं स्वरः अ अथवा आ इत्येतौ वर्णौ विहाय अस्ति। तदनन्तरम् अत्र स्वरः अस्ति, अचलः इत्यत्र स्वरः अस्ति, अतः विसर्गस्य स्थाने अत्र रेफः भवति। तदा अत्र यदा रेफः भवति, रेफेन सह यदा अत्र अकारस्य योजनं भवति तर्हि एवं रूपं भवति रकारः इति। तदा अत्र स्थाणुरचलः इति भवति। स्वरेण सह भवति चेत् एवमेव अत्र स्वरेण सहितस्य संयोगः भवति। यदि व्यञ्जनवर्णः भवति रेफस्य अनन्तरं तर्हि तत्र एवम् उपरि लिख्यते, एवं क्रमः अस्ति। अत्र इदानीं वयं पुस्तके विद्यमानानि उदाहरणानि पठामः, रेफसन्धिं च अवगच्छामः। अत्रत्यानि उदाहरणानि वयं पठामः। गुरुर्ब्रह्मा इति श्लोकम् अहं जानामि। अत्र गुरुः ब्रह्मा, विसर्गात् पूर्वं स्वरः अ अथवा आ इति विहाय अस्ति, तदनन्तरं मृदुव्यञ्जनम् अस्ति बकारः, इति कारणेन रेफः जातः। देशभक्तिर्गरीयसी, अत्रापि विसर्गात् पूर्वं अ अथवा आ विहाय अत्र स्वरः इकारः अस्ति, तदनन्तरं मृदुव्यञ्जनं गकारः अस्ति, इति कारणेन विसर्गस्य रेफः जातः। देशभक्तिर्गरीयसी, देशभक्तिः गरीयसी। इदानीं हरिर्गृहम् आगच्छत्, इदानीं हरिः गृहम् आगच्छत्। अत्रापि विसर्गात् पूर्वं अ अथवा आ विहाय स्वरः इकारः अस्ति, तदनन्तरं मृदुव्यञ्जनं गकारः अस्ति, इति कारणेन विसर्गस्य रेफः जातः। अध्ययनेन बुद्धिर्विस्तृता भवति, बुद्धिः विस्तृता, बुद्धिर्विस्तृता। अत्रापि विसर्गात् पूर्वम् इकारः इति स्वरः अस्ति, तदनन्तरम् अत्र मृदुव्यञ्जनं जातम् अस्ति, इति कारणेन अत्र रेफः जातः। गुरोर्वचनं सदा पालनीयम्, गुरोः वचनं सदा पालनीयम्। अत्र गुरोः इति विसर्गात् पूर्वम् ओकारः इति अस्ति, अ अथवा आ विहाय अत्र स्वरः अस्ति ओकारः, तदनन्तरं वकारः इति मृदुव्यञ्जनम् अस्ति, अतः अत्र विसर्गस्य स्थाने रेफः जातः। सन्धिर्मया सम्यक् अवगतः, अत्रापि सन्धिः मया अत्र रेफः जातः। रामः पितुराज्ञां पालितवान्, पितुः आज्ञा, पितुराज्ञा। अत्र विसर्गात् पूर्वम् अ अथवा आ विहाय उकारः इति स्वरः अस्ति, तदनन्तरं
स्वरः अस्ति इति कारणेन अत्र रेफः जातः अस्ति। पितुराज्ञां पालितवान्। गणपतिरादिपूज्यः लोके, गणपतिः आदिपूज्यः लोके, अत्रापि विसर्गस्य रेफः जातः अस्ति। मुनिरागतान् जनान् वरेण अनुगृहीतवान्। मुनिः आगतान्, अत्रापि अ अथवा आ इत्येतौ वर्णौ नास्तः। इकारः इति स्वरः अस्ति विसर्गात् पूर्वं, तदनन्तरं स्वरः अस्ति इति कारणेन अत्र रेफः जातः अस्ति। एवमेव भारतमातुरुन्नतिम् अहं साधयितुम् इच्छामि। भारतमातुरुन्नतिम् अहं साधयितुम् इच्छामि। भारतमातुः उन्नतिम् अहं साधयितुम् इच्छामि। भारतमातुरुन्नतिम्, भारतमातुः उन्नतिम्। अत्र विसर्गात् पूर्वम् उकारः इति अस्ति। अ अथवा आ विहाय एषः उकारः स्वरः अस्ति इति, तदनन्तरं पुनः स्वरः अस्ति उकारः इति, अतः अत्र विसर्गस्य स्थाने रेफः जातः। एवम् अत्र इतोपि उदाहरणानि दत्तानि सन्ति, अहं तानि पठामि। पठनसमये अस्माभिः मनसि तत्र रेफस्य विषये चिन्तनमपि करणीयं, केन कारणेन रेफः जातः। स्थाणुः अचलः, स्थाणुरचलः। मृत्युः ध्रुवं, मृत्युर्ध्रुवं। बुद्धिः योगे, बुद्धिर्योगे। बुद्धिः एका, बुद्धिरेका। स्थितधीः मुनिः, स्थितधीर्मुनिः। आत्मवश्यैः विधेयात्मा, आत्मवश्यैर्विधेयात्मा। शान्तिः अशान्तस्य, शान्तिरशान्तस्य। चिकीर्षुः लोकसंग्रहं, चिकीर्षुर्लोकसंग्रहं। प्रकृतेः गुणसम्मूढाः, प्रकृतेर्गुणसम्मूढाः। तैः दत्तान्, तैर्दत्तान्। अत्र रेफसन्धौ कश्चन विशेषः नियमः अस्ति। यदि अव्ययपदम् अस्ति, अव्ययपदस्य अन्ते विसर्गः अस्ति, तदनन्तरं कश्चन स्वरः अथवा मृदुव्यञ्जनम् अस्ति, तदा किं भवेत्? तदा अपि रेफः भवति। उदाहरणार्थं विसर्गः यदि अव्ययपदस्थः अस्ति, अव्ययपदस्य विसर्गः अस्ति, तदनन्तरं कश्चन स्वरः अथवा मृदुव्यञ्जनम् अस्ति, तर्हि अपि विसर्गस्य स्थाने रकारः भवति। यथा पुनः, अपि। अत्र पुनः इति अव्ययपदमस्ति, तत्रत्यः एषः विसर्गः अस्ति इति कारणेन तदनन्तरम् अत्र स्वरः अस्ति, अतः अत्र रेफः जातः। अत्र एतस्य स्थाने रेफः अस्ति पुनरपि इति। अन्यथा अन्यसन्धेः सम्भावना भवति, किन्तु अत्र यदि अव्ययपदम् अस्ति तर्हि अत्र रेफः एव भवति इति अत्र कश्चन विशेषः अस्ति। पुस्तकस्थानि उदाहरणानि वयं पश्यामः, अनन्तरम् अवगच्छामः। अत्र उदाहरणे अव्यवस्थविसर्गस्य अनन्तरं कदाचित् स्वरः अस्ति, कदाचित् मृदुव्यञ्जनम् अस्ति। तानि वयं पठामः, अवगच्छामः च। यथा अग्रिमम् उदाहरणमस्ति प्रातः गच्छति। अत्र अव्ययपदम् अस्ति प्रातः, तदनन्तर्गतरूपेण विसर्गः अस्ति, अनन्तरं गच्छति इति मृदुव्यञ्जनम् अस्ति, अतः प्रातर्गच्छति इति अस्ति। अन्तः भागः अन्तर्भागः, अत्रापि अव्ययस्थः विसर्गः, तदनन्तरं मृदुव्यञ्जनम् इति कारणेन रेफः जातः। स्वः लोकः, अत्रापि अव्ययस्थः विसर्गः, तदनन्तरं मृदुव्यञ्जनं लकारः अस्ति इति कारणेन रेफः अस्ति, स्वर्लोकः। पुनः वद, पुनर्वद, अत्रापि पुनः अव्ययपदम् अस्ति, तदनन्तरं
वकारः इति मृदुव्यञ्जनमस्ति, अतः अत्र पुनर्वद इति रेफः विसर्गस्य स्थाने जातः अस्ति। अभ्यासाः सन्ति। अत्र गुरुः अयं, गुरुरयं, बुद्धिः उत्तमा, बुद्धिरुत्तमा। अत्र वयम् एतान् अभ्यासान् कुर्मः। तथा अत्र रेफसन्धेः सामान्यनियमः वा विशेषनियमः वा इत्यपि अवधानपूर्वकं वयम् अभ्यासान् लिखामः। पुनः उत्तरमालातः वयं स्व अभ्यासान् मेलयित्वा तस्य परिशीलनमपि कर्तुं शक्नुमः। द्वितीय अभ्यासे सन्धिच्छेदः करणीयः अस्ति। तत्र अस्माभिः यथा शुद्धिर्भवतु इति अस्ति, शुद्धिर्भवतु तत्र शुद्धिः भवतु इति। अत्रापि वयं रेफनियमान् मनसि आकलयि वयम् अभ्यासान् लिखामः।